सूर्याष्टकम् आदिदेवा नमस्तुभ्यं प्रसीदा मम भास्करा दिवाकरा नमस्तुभ्यं प्रभाकरा नमोऽस्तु ते सप्ताश्वरदमारूढं कश्यपात्मजं श्वेतपद्मदरं देवं तं सूर्यं प्रणमाम्यहं लोहितं व्रदमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् త్రైగుణ్యం మహాశూరం బ్రహ్మ విష్ణుమహేశ్వరం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం బృంహితం తేజసం పుంజవం వాయురాకాశమే ప్రభుస్వం సర్వలోకానాం तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हारगुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं लोककर्तारां प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं श्रीविष्णुं जगतां नादां ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याश्चकं पटे नित्यं ग्रहपीडाप्रनाशनम् ग्रह अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि एत्यजन्ति रवेर्दिने नाव्याधिशोक दारिद्र्यम् सूर्यलोकम् च गच्छति